वाक्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ पार्वती परमेश्वरौ। दिलीपः राजा सुदक्षिणया सह वनं प्रति गच्छति। अधुना आश्रमं प्रति आगतवान् अस्ति। आश्रमे सायंकालसमये सः प्राप्तः। सायंकाले आश्रमेषु काः काः क्रियाः प्रचलन्ति तासां क्रियाणाम् अत्र वर्णनं क्रियते। It's evening time, so what they do, what Rishiputra, Rishikanya, Rishipatnis or Rishis do, and what other people or other animals etc. what they are doing. So now Kalidas is picturizing and showing us how that ashrama kriyas are happening. First he said that when Dilipa and Sudakshina came over the ashram, Rishi Munis were returning from forest. And why they have gone for forest, another forest? So they say कंद मूल इत्यादिकम आनेतुम समित कुश इत्यादिकम आनेतुम. They went for samit, kush and food, and they are returning with samit and food, kusha food, whatever they required. That was one picture. Another picture also we saw where there were rishi kanyas. Those rishi kanyas were watering trees, and after watering immediately they just go away from that vriksha. Why this kind of? Because they wanted to get the rest of the birds. हाँ, तो यत् ऊटज समीपे वृक्षाः भवन्ति स्म तत्र तेषां सिञ्चनं कृत्वा आलवालेषु यत् जलं भवति तत् जलपानार्थं पक्षिणः आगच्छन्ति स्म. तेषां पक्षिणां विश्वासाय दूरे गत्वा ताः ऋषिकन्याः तत्र तिष्ठन्ति स्म. They used to stay. That was another picture. Another picture we saw regarding mriga etc., deer etc., where those deer they have eaten their grass whatever they used to, and this is evening time, so they are sitting near Utaja where Rishi Patnis have collected the grain which was spread to get dry. So that is the another picture. Now let's see what happens, how they reached the ashram. Okay, this one we have to see. अथ यन्तारमादिश्य धूर्यान् विश्रमयेति सः तामवारोहयत्पत्नीं रथादवततार च. सः राजा अवततार. He came down from Ratha. Katham ath naam anantaram. When he reached that ashrama, thereafter, then what he did? Yantaram adishya is a 11th form. Adesham kritva adesham nama, he said. आदेश को क्या बोलेंगे? आज्ञाम दत्वा, आज्ञाम प्रदाय. Like having said. Can you? Having said to Yanta. Yanta means charioteer. Here Yanta means charioteer. Yantaram adishya. What did he say? Dhuryan vishramaya. Tvam dhuryan vishramaya. You give the rest to horses. Then what he did? Raja did. Saha Raja Dilipah. Tam Sudakshinam.
तां पत्नीम अवारोहयत, अवारोहयत, अवरोहति, अवरोहति, हाँ आरोहति, क्षम्यताम, आरोहति ऊपर जाना, अवरोहति नीचे आना, तो अवारोहयत इट इज पास्ट टेंस. सो ही मेड हिज वाइफ टू कम डाउन, तो हाथ पकड़ के उन्होंने उतारा होगा, और खुद भी अवततार च, he also came down from that rath. So that is the idea. अथ सह यंतारम धूर्यान, धूर्यान विश्रामय, यहाँ ऐसा रखना चाहिए. धूर्यान विश्रामय इति आदिश्य ताम पत्नीम रथात अवारोहयत सह च स्वयं अवततार इति कर्तुं शक्यम्. मल्लिनाथः सरलः श्लोकः इति कृत्वा अग्रे सरामः. अथ नाम आश्रम प्राप्ति अनन्तरं सः कः, राजा दिलीपः. यन्तारं नाम किं, सारथिं. पश्यन्तु, सारथि इत्यस्य कृते नूतनः शब्दः यन्ता इति स्मरन्तु. अश्वानां कृते एकः शब्दः, पुनः नूतनः शब्दः अस्ति. एकः शब्दः दृष्टः, श्रान्तवाहनः. श्रान्तवाहन, वाहनः नाम अश्वः इति एकः शब्दः दृष्टः आसीत् पूर्वम्. अधुना नूतनः शब्दः अस्ति अश्वानां कृते, धूर्याः, युग्याः. नाम किं, धूः इत्यस्य भारम् इति अर्थः. धूरं वहन्ति इति धूर्याः, नाम भारं वहन्ति इति भारवाहकाः खलु इति कृत्वा ते अश्वाः. धुरन्धर शब्दः अपि अनेन एव साध्यते. धूरं नाम भारं. यः सर्वेषां जनानां भारं वहति सः धुरन्धरः नेता, मोदी. अस्तु. धूर्यान् रथाश्वान् विश्रामय. विश्रामय इति सरलः प्रयोगः. त्वं तान् विश्रामय इति अर्थः. तान् अश्वान् विश्रामय, रथ अश्वान् विश्रामय. किमर्थं, यतो हि गतश्लोके उक्तम् आसीत् श्रान्तवाहनः यस्य अश्वाः श्रान्ताः जाताः इति पूर्वं कालिदासेन सूचितम्. इति कृत्वा राज्ञापि तद् ज्ञायते, मम अश्वाः श्रान्ताः इति कृत्वा सः सारथिम् आदिशति तान् विश्रामय इति. आदिश्य आज्ञाप्य. पश्यन्तु, सः एव शब्दः अत्र लब्धः, आज्ञाप्य इति भवति. तां पत्नीं रथाद् अवारोहयत्, अवतारितवान्, स्वयं च अवततार. अवतार इसका अर्थ होता है नीचे आना. तो उन्होंने अवततार मतलब उन्होंने अपनी पत्नी को नीचे लाया और स्वयं भी उस रथ से नीचे आए. अवततार लिट लकार उन्होंने परोक्ष लिट यूज किया. ओके. विश्रमय इति रस्व पाठे अजनि जनिजुष इति मित्वे मितां रस्व इति. ओके. श्लोक मध्ये तत्र विश्रामय इति अपि भवितुम् अर्हति, विश्रमय इति अपि भवितुम् अर्हति. दीर्घपाठे मितां रस्वः इति सूत्रे वाचित् विरागे इत्यतोः वा इत्यनुवर्तते. व्यवस्थित विभाषाश्रयणत्वात् रस्वाभावः इति वृत्तिकारः. वस्तुतः अत्र कमेंट्री मध्ये विश्रामय इति प्रदत्तं, तत्र रस्व अभावः अस्ति, विश्रमय इति नास्ति. इति चेत् कथं, तस्य कृते पंक्ति दीयते, अधः पंक्ति वर्तते खलु. तद् श्लोक मध्ये विश्रमय इति वर्तते, कमेंट्री मध्ये विश्रामय इति वर्तते. तस्य एवं प्रतिपादनम् अत्र प्रदीयते मल्लिनाथेन. अस्तु, व्याकरणस्य विशेषः त्यजामः तत्. हाँ, अग्रे गच्छामः. अधुना किं भवति? अधुना यदा ते आश्रमं गतवन्तः, तौ उभावपि गतवन्तौ, तदा किम् आश्रमजनाः किं कुर्वन्ति?
तस्य चित्रं पुनः अत्र वर्तते। तस्मै सभ्या सभार्याय गोप्त्रे गुप्ततमेन्द्रियाः अर्हणामर्हते चक्रुः मुनयोर्नयचक्षुषे। अधुना भवन्तः अन्वयं कर्तुं प्रयतन्ते वा, इच्छन्ति वा? Do you want to do anvay etc, or shall I continue? Okay, I will continue. Next time I will ask you, चक्रुः कृतवन्तः, कृतवन्तः इति अर्थः। they did, who did? सभ्याः, साधवः, मुनयः। सभ्य इति शब्दस्य साधुपुरुषः इति अर्थः। साधुपुरुषाः चक्रुः। किं चक्रुः इति अन्वेष्टव्यम्। अर्हणां चक्रुः। अर्हणाम् इत्यस्य अर्थः भवति पूजा। सो पूजां चक्रुः। एतावत् स्पष्टम्? अत्र अन्वयम् एव दर्शयामि। अस्तु, सभ्याः इतोपि ते के कीदृशाः आसन् मुनयः? गुप्ततमेन्द्रियाः। गुप् इत्यस्य रक्षणम् इति अर्थः भवति, गुप् इति धातोः। गोपयति, रक्षयति इति अर्थः। गुप्ततमेन्द्रियाः यैः पुरुषैः, यैः मुनिभिः स्वकीयानि इन्द्रियाणि रक्षितानि। रक्षितानि नाम कंट्रोल कृतानि वर्तन्ते, शमितानि दमितानि वर्तन्ते इति अर्थः। दमः शमः यः उच्यते खलु, तदेव अस्य अर्थः। तादृशाः मुनयः अत्र सन्ति यैः स्वकीयानाम् इन्द्रियाणां निग्रहः कृतो वर्तते। तादृशैः मुनिभिः अथवा ते मुनयः किं कृतवन्तः? अर्हणां चक्रुः। अर्हणां नाम पूजां कृतवन्तः। कस्मै पूजितवन्तः? अथवा कस्य कृते पूजा विहिता? कस्य पूजा विहिता? उच्यते तस्मै। तस्मै नाम कस्मै? दिलीपाय। किन्तु कीदृशाय दिलीपाय? उच्यते सभार्याय। सभार्याय, यः भार्यया सहितः वर्तते, सः पुरुषः सभार्या इति उच्यते। सभार्यः इति उच्यते, क्षम्यताम्। तस्य चतुर्थी यदि कुर्मः चेत् कीदृशं भवति? सभार्याय दिलीपाय अर्हणां चक्रुः। दे worshipped or they welcome Raja Dilipa who was present along with his wife. That is one adjective for Dilipa. Another adjective, Goptre. Right now I have already given Gupta ityasya artha. Gopayati, Rakshati, one who protects. It's called Gopta. So Goptre would be Chaturthi Vibhakti. Tasmai Goptre Arhanam Chakruhu. One who is a protector of all. They worshipped him. Another adjective for Raja Dilipa again. Naya Chakshushe. Interesting. Naya means Niti Shastram. Chakshusha. Okay. Chakshusha. Tasya Chaturthi yadi kriyate Chakshushe. Naya Chakshushe Arhanam Chakruhu. One who knows Niti Shastram, ethics, justice, principles of justice or rules. That person means Raja Dilipa. Naya Chakshushe is the adjective, Goptre is the adjective, or Sobharyaya is adjective for Dilipa. So, in short, they just worship Raja Dilipa, who was, Gopta, one who was along with wife, one who knows or who is a Jnani. Him they all worshipped. That is the meaning. Sabhayam sadavah iti sabhyaha. Asya arthadvayam. Sabhayam
साधवः नाम प्रथमः अर्थः प्रतिपाद्यते। यः पुरुषः सभायां राजसभा भवतु वा शास्त्रसभा भवतु, शास्त्रार्थ भवतु वा वाक्यार्थः भवतु, यत्र सः सभ्यः भवति, साधु भवति, सः पुरुषः सभ्यः इति उच्यते। नाम किं? वन हू इज वेल वर्स्ड इज कॉल्ड सभ्यः। किसी भी सभा में यदि कुछ बोलने का प्रसंग आए तो जो उचित बोले, जो सभा में साधु है ना, उसको सभ्य बोलते हैं। ये हो गया एक मीनिंग। दूसरा, हमें जो पता है, सभ्य मतलब साधु व्यक्ति। एक तो वेल वर्स ऐसा अर्थ ले सकते हैं, दूसरा तो जो आचरण से साधु है उसको भी सभ्य कहा जाता है। तो सभ्य शब्द कैसे बना? सभाया यः इति यः प्रत्यय तत्र कृतः सभ्यः इति शब्दः निष्पादितः। कस्मात् निष्पादितः? सभा इति शब्दात्। गुप्ततमेन्द्रियाः, तत्र तमो तादृशं दृश्यते, किन्तु शब्दः वर्तते गुप्ततमेन्द्रियाः। नाम किम्? अत्यन्त नियमित इन्द्रियाः, नियमनं कृतं वर्तते इन्द्रियाणां। कंट्रोल मध्ये सन्ति सर्वेपि सेन्स्, सर्वेपि इन्द्रिय, सर्वाण्यपि इन्द्रियाणि। अस्तु। मुनयः, मुनि नाम किं? मननात् मुनयः, ये मननं कुर्वन्ति इति कृत्वा मुनयः। सभार्याय, सभार्यायः शब्दः सरलः वर्तते, तस्य उपरि कमेण्ट्री न क्रियते। सभार्याय सपत्न्ये, पत्नये, सपत्न, सपत्नये इति पुल्लिङ्गः सपत्न इति शब्दः भवितुम् अर्हति। सपत्नये, सकान्ताय इति वक्तुम् अर्हामः। सजायाय इति। गोप्त्रे, गोप्त्रे इत्यस्य रक्षकाय। नयः शास्त्रम् एव चक्षुः, हाँ, तत् तत्त्वादे तत्त्वाव तत्तौ नयशास्त्रम एव चक्षुः। अगला वाला शब्द कुछ कट हुआ है क्या? तत्वावेदकम, ओके। तत्तु आवेदकम प्रमाणम यस्य तस्मै। नय शास्त्र ही जिसका चक्षु है, जिनके आंखें। Is the whole in book? Kshamyatam. In book there is the whole word. What is that? Chakshustatvat तत्वा vedakam. वेदकम, राइट? Yeah. Yes. Chakshustatvat vedakam. ठीक है। तो You नय have शास्त्र ही शास्त्रमेव नेत्र है। then chakshustatvat. हाँ, नय शास्त्र मतलब न्याय शास्त्र है ना, जिसका नेत्र है। मतलब क्या इसका अर्थ होगा? तत् तू आवेदकम, आवेदकम प्रमाणम। नय शास्त्र ही जिसके लिए प्रमाण है, मतलब जो न्याय को फॉलो करता है, रूल्स को फॉलो करता है, उसके लिए न्याय शास्त्र ही जिसके लिए प्रमाण है, उसको बोलते हैं नए चक्षुष। उसकी चतुर्थी कर देंगे नए चक्षुषे। हाँ ठीक है। और एक शब्द मैंने मिस कर दिया, हाँ, यहाँ और एक विशेषण है। यहाँ एक शब्द डालना भूल गया मैं। अर्हते, अर्हते, अर्हते मतलब वन हु इज एलिजिबल, हु इज कैपेबल। तो वन हु इज वर्थी, दैट वे वी कैन टेक। अर्हते प्रशस्ताय, पूज्याय, वन हु इज ऑनरेबल, रिस्पेक्टेड। अर्हः इति प्रशंसायाम् इति शत्रुप्रत्यय, अत्र शत्रुप्रत्यय उपयुक्तः। अर्हते इति चतुर्थी एकवचनं कृतम्। अर्हते, वन हु इज प्रेजवर्थी अथवा वन हु इज एलिजिबल टू रिसीव पूजा। तस्मै राज्ञे, किमर्थं राज्ञः पूजा क्रियते? स्वदेशे राजा पूज्यते, कस्मात्? सः सर्वेषां पिता अस्ति खलु इति कृत्वा, सर्वेषां पालनं करोति इति कृत्वा सः पिता। तस्मै राज्ञे अर्हणां
नाम पूजां चक्रुः, पूजां कृतवन्तः। पूजा इत्यस्य कृते, अर्हण इत्यस्य कृते पूजा शब्दः कुत्र उपयुक्तः? प्रमाणं दीयते। पूजा नमस्य अपचितिः सपर्या पर्यार्चा अर्हणाः समाः। सो अर्हणा शब्द अमरकोश में दिया है, इसलिए उन्होंने अर्हणा इसका अर्थ किया पूजा। ये भी क्लियर है। आगे अधुना सरलः श्लोकः, विषयः किञ्चित् सरलः वर्तते इति कृत्वा अधुना आश्रमं ते गतवन्तः। आश्रममुनिभिः तयोः स्वागतं कृतम्। अनन्तरम् अधुना राजा दिलीपः वसिष्ठं द्रष्टुं गच्छति। प्रथमदर्शनं वसिष्ठस्य कथं भवति तस्य वर्णनं, कथं वसिष्ठः उपविष्टः अस्ति, कया सह वर्तते, किं कुर्वन् वर्तते, तस्य चिन्तनम् अत्र प्रदीयते। विधेः सायन्तनस्यान्ते सददर्श तपोनिधिम् अन्वासितमरुन्धत्या स्वाह एव हविर्भुजम् इति अन्वयं पश्यामः साक्षात्। ददर्शः, सः ददर्श, सः राजा दिलीपः ददर्श, ददर्श नाम दृष्टवान्। he saw. What he saw? When he saw? उच्यते सायन्तनस्य अन्ते, सायंकाले इति अर्थः। सायंकाले सः दृष्टवान्। किं दृष्टवान्? विदेहे अन्ते दृष्टवान्। विदेहे अन्ते सायंक्रिया या भवति, संध्यादि क्रियाः या भवन्ति तस्याः अन्ते सः किं दृष्टवान्? तपोनिधिं दृष्टवान्। सः तपोनिधिं दृष्टवान्। कीदृशं तपोनिधिं दृष्टवान्? अन्वासितं तपोनिधिं दृष्टवान्। कया अन्वासितं, कया सह अन्वासितम्? उच्यते अरुन्धत्या अन्वासितं तपोनिधिं दृष्टवान्। वन हू इज सिटिंग along with Arundhati. How he is looking like? स्वाहया अन्वासितं हविर्भुजम् इव। विशेषणं पश्यन्तु, तत्र उपमा पश्यतु। हविर्भुजं नाम अग्निः। अग्निः कीदृशः भवति? स्वाहया अन्वासितं भवति। नाम किं? यदा यदा वयं हविर् नाम यज्ञादिकं कुर्मः, अग्निः भवति। अग्निमध्ये वयं किमपि अर्पयामः, तदुच्यते स्वाहा इति शब्देन। यदा त्यजामः किमपि, अग्निमध्ये स्थापयामः किमपि, स्वाहा इति शब्दम् उच्चारयामः। इति कृत्वा स्वाहा इति अग्नेः पत्नी वर्तते इति विशेषः। यथा we have seen difference between swaha and swada, right? नमस्वस्तु अलम् योगाच्च इति सूत्रम्। तत्र अग्निः, अग्निमध्ये यत्किमपि स्थाप्यते तत् स्वाहा इति शब्देन प्रतिपाद्यते। अत्र किं वैशिष्ट्येन किम् अवगन्तव्यम्? अत्र स्वाहा इज अ wife of fire. So how there would be always connection between Swaha and Agni. In the similar way, Arundhati and Taponidhi Vashishta are always together. Now they are sitting together. That is the meaning here. So now let's see word by word. सह राजा दिलीपः सायन्तनस्य नाम सायंभवस्य, सायंकालस्य। विदेहे, विदेहे नाम किं? जप होम आदि अनुष्ठानस्य अन्ते। विदेहे अन्ते, विधि नाम जप होम आदि अनुष्ठानं, तस्य अन्ते अवसाने। अन्ते मतलब अवसाने। अरुन्धत्या अन्वासितं नाम किं? पश्चात् उपवेशनेन उपसेवितं। She was sitting after किं? Taponidhi. Taponidhi means Vashishta. She was sitting after or behind what? Taponidhi. Vashishta. That is the meaning. And she was serving him.
This is how Raja Dilipa saw Vasishtha. So Raja Dilipa saw Vasishtha, who was getting served by Dharmapatni Arundhati. That is the sin. कर्मणिक्तः अन्वासितम् आस धातोः तद्रूपम् अस्ति, कर्मणि रूपम् अस्ति, क्त प्रत्यांत रूपं वर्तते व्याकरणांशः। उपसर्गवशात् सकर्मकत्वं। हाँ, वस्तुतः आस इति धातुः अकर्मकः, किन्तु तत्र तपोनिधिम् इति कर्मणि प्रयोगः दृश्यते, तपोनिधिम् इति कर्म दृश्यते चेत् तत्र किमर्थं सकर्मकत्वं, कथं सकर्मकत्वम् इति चेत् प्रतिपाद्यते। तत्र यद्यपि आस् धातु अकर्मकः वर्तते, किन्तु यदा तत्र उपसर्गः आनीयते तदा तस्य सकर्मत्वकम् अपि भवति इत्यर्थः। तो वहाँ अन्वासितम अनुपसर्ग लगाने के कारण अभी वो धातु सकर्मक हो गया, ऐसा अर्थ है। ओके। स्वाहया नाम स्वाहा देव्या अन्वासितम हविर्भुजम इव ददर्श। इसका अर्थ मैंने बताया, जैसे अग्नि स्वाहा देवी से सेवित होता है, वैसे ही वशिष्ठ जी अपनी धर्म पत्नी से अरुंधसी से सेवित किया जा रहा है। उस वशिष्ठ जी की सेवा की जा रही है अरुंधति के द्वारा, जैसे अग्नि की सेवा स्वाहा करती है। ओके। अन्वासनम च अत्र पतिव्रता धर्मत्वेन उक्तम। अत्र अन्वासित ऐसा जो शब्द यूज किया गया है, उस शब्द से वो क्या दिखाना चाहते हैं कि पतिव्रता अरुंधति के द्वारा इनकी सेवा हुई वशिष्ठ जी की। What they did after reaching the ashrama and after looking at Vasishtha and Arundhati, तत्र वर्णनं करोति कालिदासः। तयोर्जगृहतुः पादान् राजा राज्ञी च मागधी, तौ गुरुर्गुरुपत्नी च प्रीत्या प्रतिनन्दतुः। सरलः श्लोकः, बहु सरलः वर्तते। अर्थः तयोः, तयोः कयोः, वशिष्ठ अरुन्धत्योः। जगृहतुः, जगृहतुः नाम दे कैच्ड, व्हाट दे कैच्ड, पादान। बहुवचनं वर्तते, कस्मात् बहुवचनं, यतो हि वशिष्ठः च अरुन्धती च पुरुषद्वयं खलु इति कृत्वा पादान, चत्वारः पादाः वर्तन्ते खलु इति कृत्वा पादान। जगृहतुः, कौ जगृहतुः, किन दोनों ने उनका पैर का ग्रहण किया, राज्ञी च राजा च इति। राजा इत्यस्य कृते अपरं विशेषणं नास्ति, दिलीपः इति कर्तुं शक्यते। राज्ञी नाम सुदक्षिणा, which is from which has born from Magadha वंश, so मागधी, मागधी राज्ञी राजा च तयोः वशिष्ठ अरुन्धत्योः पादान् जगृहतुः इति प्रथमम्। तदनन्तरं किम् अभूत्, तौ तौ वशिष्ठ अरुन्धती, तस्य अत्र उच्यते गुरु वशिष्ठः गुरुपत्नी अरुन्धती च प्रीत्या प्रतिनन्दतुः, प्रतिनन्दतुः, प्रतिनन्दतुः नाम तौ प्रसन्नं कृतवन्तौ इति अर्थः। आशीर्वाददानेन, आशीर्दानेन ते प्रसन्नं कृतवन्तः इति अर्थः। तो क्या हुआ, इन्होंने जाकर के, यद्यपि राजा है लेकिन पुरोहित जो होते हैं, जो कुलगुरु होते हैं, उनका सम्मान राजा लोग भी करते हैं। वो दोनों भी पति पत्नी वहाँ जाकर के
राजा वशिष्ठ जी का और अरुंधति जी का पाद ग्रहण करते हैं, मतलब नमस्कार करते हैं, जो भी क्रिया करनी चाहिए गुरु के लिए। और उससे प्रसन्न हो करके उनको प्रसन्न करने के लिए, राजा दिलीप को और सुदक्षिणा को प्रसन्न करने के लिए उन्होंने आशीर्वाद दिया होगा। इसलिए गुरु और गुरु पत्नी दोनों ने भी उनको आह्लादित किया, आनंदित किया और प्रसन्न किया। प्रतिनंदतु का अर्थ होता है प्रसन्न किया। इतना क्लियर है? इनका अन्वय कैसे दिया है? मागधी राज्ञी राजा च तयोः द्वयोः पादान् जगृहतुः। तदेकं वाक्यम्। अपरं तदनन्तरं किम् अभूत्? गुरुपत्नी गुरुश्च तौ प्रीत्या प्रतिनन्दतुः। The king and the queen, the princess of Magadha, seized or touched their feet in adoration, and the spiritual guide and his wedded spouse greeted them with affection in return. Nice. अभी मल्लिनाथ जी को देखते हैं जरा। मागधी मगध राजपुत्री, मगध राज्ञः पुत्री इति समस्त पद विग्रहम्। राज्ञी सुदक्षिणा राजा च तयोः अरुन्धति वसिष्ठयोः पादान् जगृहतु। सरलं वर्तते। पादः पदं पद पत् अंग्री चरणः अस्त्रियाम् इत्यमरः। अयं शब्दः स्त्रीलिंगे न भवति, पुल्लिंगे भवति। पादग्रहणं नाम अभिवादनम्, अभिवादनं दे डिड। गुरुपत्नी गुरुश्च कर्तारौ, अत्र कर्तृपदं पुनः। सा च सह च तौ सुदक्षिणा दिलीपौ कर्मभूतौ। Now in next sentence, in last sentence, who is karta? Gurupatni gurushcha karta. The subject of this sentence is Gurupatni and Guru. And what is object of this sentence? Tau nama sudakshina dilipau karma bhutau. They are object of this sentence. Pritya nama harshena pratinandatuhu. Pratinandatuhu आशीर्वादादिभिः संभावनायां चक्रुतुः इति अर्थः। आशीर्वादेन वचसा ते प्रसन्नं कृतवन्तः इति अर्थः। दोनों को प्रसन्न किया, इतना ही अर्थ है। तो ये भी सरल था। आगे जाकर के हम अगला वाला देखते हैं। तमातिथ्य क्रिया शांतरतक्षोभ परिश्रमं पप्रच्छ कुशलं राज्ये राज्याश्रम मुनिं मुनिः। एकः मुनिः अपरं मुनिं कुशलं प्रपच्छ। नाउ एक मुनि तो हमें पता है, वशिष्ठ मुनि। दूसरे मुनि कौन है? तो बहुत अच्छा विशेषण उन्होंने यूज किया है, राज्याश्रम मुनिम कुशलम प्रपच्छ। राजा दिलीप को कुशल पूछा गया, लेकिन कैसे है वो राजा, मुनि कैसे बन गए हो? तो बोलते जिनके लिए संपूर्ण राज्य ही आश्रम की तरह है, और उस आश्रम के, राज्य रूपी आश्रम के जो मुनि हैं, ऐसे मुनि को वशिष्ठ मुनि जी ने प्रश्न पूछा। देखो कैसी वाक्य रचना है, ये कालिदास जी की वैशिष्ट्यता। तम इतोपि एकम अधुना गत श्लोके श्रांतवाहनः इति उक्तम। कार तो मतलब अश्व तो शांत हो गए, थक गए, लेकिन राजा रानी थके नहीं क्या? वो बोले राजा रानी भी थके। अभी वो बोलते हैं तम दिलीपम आतिथ्य क्रिया शांत रतक्षोभ परिश्रमम। ही वॉज टायर्ड बाय वॉट? रतक्षोभ परिश्रमम। दिलीपम जो रथ के क्षोभ से, रथ के हिलने से, और रथ थोड़ी ना अपने रेलवे जैसा चलता है, अथवा है ना, वो तो हमेशा ऊपर नीचे रास्ता जैसा होगा वैसे चलेगा। रथ के क्षोभ से जो शांत हो चुका था, अभी उनकी शांति करनी है। ऐसे राजा की शांति करनी है, कैसे करेंगे? आतिथ्य क्रिया शांत, जिनका आतिथ्य किया गया है, आतिथ्य रूपी क्रिया से जो शांत हुए हैं।
अभी कठोपनिषद में आपने पढ़ा होगा, अतिथि ही कथम प्रविशति, पठितं खलु, अधीतं खलु? अग्निरूपेण प्रविशति, तत्र कश्चन शब्दः युक्तः वर्तते, तत्र योजितः वर्तते। अतिथिर्प्रविशति गृहान्, मम सखा नाम बुद्धौ न स्फुरति अयं सः शब्दः, किन्तु वर्णनम् एवं वर्तते। यः कोऽपि अतिथिः आगच्छति सः अग्निरूपवत् भवति, अग्निवत् भवति, नव दहन इव प्रविशति इति अर्थः। इति कृत्वा तस्मै प्रथमं शान्तकरणीयं भवति। अयं राजा यद्यपि राजा किन्तु अतिथिरूपेण आगतः इति कृत्वा तस्यापि शान्तिः भवेत् इति कृत्वा किं कृतम्, अतिथि देवो भव इति उक्तिः वर्तते। अतिथिः देवः यस्य कृते वर्तते इति अहं भवेयम् इति आकांक्षा वर्तते। मतलब अतिथि ही जिसका देव है ऐसा मैं हो जाऊं, ऐसा आप हो जावे, ऐसा उस मंत्र का अर्थ है। ठीक है, अभी राजा दिलीप अतिथि रूप से आए हैं, वो श्रांत है, तो उनको शांत करना है, श्रांत व्यक्ति को शांत करना होता है, तो उनका अतिथि क्रिया से अभी वो शांत हो गए। साक्षात वशिष्ठ जी ने उनको आह्लाद मतलब आशीर्वाद चाहूसी दिए हैं, इसलिए वो शांत हो गए। और उसके बाद क्या हुआ, वशिष्ठ जी ने क्या किया, मुनि ही राज्ये, अत्र राज्ये इति वैषयिक सप्तमी वर्तते, राज्य विषयकम कुशलम पप्रच्छ इत्यर्थः। राज्य में क्या चल रहा है, आपके राज्य में क्या चल रहा है फिलहाल, ऐसे करके उन्होंने पहले तो क्या चल रहा है, आपका कुशल मंगल है कि नहीं, बाद में आपके राज्य में क्या चल रहा है। राज्य में क्या चल रहा है मतलब बहुत सारा विचार है अर्थशास्त्र में, या यदि ग्रंथ में देखे शास्त्र ग्रंथ में, तो राज्य के सप्त अंग होते हैं, अभी वो विषय आएगा। सप्त अंग, राज, स्वामी, अमात्य, मित्र, कोश, ये सारी चीजें 7 अंग होते हैं। वो सब कुशल तो है ना, ऐसा अर्थ होता है। तो वशिष्ठ जी ने वो पूछा। ठीक है, हम समय समाप्त प्राय है, आगे बढ़ते हैं, मल्लिनाथ जी को देखते हैं। मुनि ही वशिष्ठ मुनि ही आतिथ्यम ओके, आतिथ्यम इति आतिथ्यम जो भी है, आतिथ्यस्य क्रिया तया शांतः रतक्षोभेन यह परिश्रमः सह तम तथोक्तम। मतलब आतिथ्य रूपी क्रिया के द्वारा जिसका रतक्षोभ से हुआ जो परिश्रम है वो शांत हो गया है। ऐसा व्यक्ति कौन है, राजा दिलीप, जो शांत हो गया। अभी राज्यम एव आश्रमः तत्र मुनिम, राज्य ही जिसका आश्रम है वहां रहने वाला जो मुनि है, ऐसा राजा दिलीप, राज्याश्रम मुनिम। ओके, मुनितुल्यम इति तम दिलीपम राज्य विषयकम कुशलम